कपर्दिने च व्युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च श्रीविष्टाय च नमो वेणुष्टमाय ज्येष्ठमने च नमो सर्वाय च वामनाय च नमो भूर्भवे च ऋषीयसे च नमो वृद्धाय च संवृद्धने च नमो अग्र्याय च प्रथमाय च नमः शवे च जयाय च नमः शीघ्र्याय च शीघ्राय च नमः ऊर्याय वस्त्रयाय च नमः सुमोदस्याय च द्वीराय नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च वरदाय च नमो मध्यमाय च वगल्भाय च नमो जघन्याय च बुद्ध्याय च नमः सोऽभ्याय च मृतसंज्ञाय च नमो याम्याय च क्षेम्याय च नमो उर्मर्याय च कल्याय च नमः सोऽभ्याय च वसान्याय च नमो वन्याय च गक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आसुषेणाय च सुरदाय च नमः सूराय च वरुन्धते च नमो वर्मिणे च वरुहिणे च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो धृष्णवे च प्रधाय च सुसन्मने च नमः नमः काट्याय च नीत्याय च नमः सूर्याय च सरस्याय च नमो नाद्याय च वैशन्ताय च नमः कूप्याय च भट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तुपाय च नमो हर हर नमः सोमाय च रुद्राय च नमः साम्राय च अरुणाय च इन्द्रेभ्यो नमः स्वाहाय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च शिवताय च नमः कीर्त्याय च पूजाय च नमः वाक्याय च वाक्याय च नमः प्रकरणाय चोत्तरणाय च नमः कार्याय च राज्याय च नमः शेषाय च प्रेम्याय च नमः श्रीकत्याय च नमः शाक्याय च कम्परेशाय च नमो हरदज्ञाय च ज्येष्ठाय च नमः वागं सत्याय च रजस्याय च नमः सुष्टाय च हरिताय च नमो भूत्याय च लभ्याय च नमः पूर्याय च सूर्याय च नमः वर्ण्याय च वर्णसंज्ञाय च नमो गुरमाणाय च विघ्नते च नमः विघ्नते च प्रक्षिते च नमो मद्गिरिकेभ्यो देवानां मुदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्तेभ्यो नमः निहतेभ्यो नमः विहतेभ्यः नमस्ते दरिद्रन्निरोहिता तेषां पुरुषाणां येषां पशूनां मा भेर्मारोमो तेषां किञ्चनामते याते रुद्रशिवाहरेषति शिवा रुद्रस्य भेषति दयानामृतजीवसे इमागं रुद्राय नमसे कपद्दिने श्रेयत्रीराय प्रभरामहे मतिम् तथा दशासद्धिपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातरम् गुणानो रुद्रोदनो मयस्कृते श्रेयत्रीराय नमसा विधेमते यच्छन्दयोश्चमन्वाय देविता तस्याम तव रुद्रप्रणीतौ मानो महान्तमुदमानो अर्धकं सर्वमानमुखिलं मानो वदे पितरं मोदमातरं प्रियामानस्तनुवो रुद्रवीर्यः मानस्सोपेतनये मान आयुषि मानो घोषुमानो अस्मेषुरीरिषः वीरान् मानो रुद्रभामितोपदीर्घविश्वन्तो नमसा विधेमते आरात्रे भोग्नं प्रपूरुषग्ने श्रेयत्रीराय सोन्नमस्मे चे अस्तु देवमुखास्तुमुखम् गणाचरित्रे रुद्रस्तवानो मन्यन्ते अस्मद्विवन्तु सेनाः परिणो रुद्रस्य हेतुर्नक्तपरिद्वेषस्य धर्मतिरधायोः अवस्थिरा भगवत्यस्तनुष्वमेव श्लोकाय कनयाय मृणया नीकृष्णमशिवतमशिवो नः सुमना भव परमे पृष्ठमायुधं निधाय प्रत्युम्बसानाशरपिनाकं बिभ्रतायि विकलितविलोहितनमस्ते अस्तु भगवः यास्ते सहस्रं हेतयोन्यमस्मन्निमपश्कुताः सहस्राणि सहस्रनामाभुवोऽन्तरिक्षे भवाधि नीलग्रीवास्त्रिकण्ठाः सर्वाङ्गरक्षमाचराः नीलग्रीवास्त्रिकण्ठादिवगुं रुद्रा उपसृताः
पिबन्ति पात्रेषु पिबतो जनाः ये पदाम्बतिरक्षयैलभृतायव्यः ये तीर्थानि प्रचरन्ति सुगावन्तो निषङ्गिणः य एतावन्तस्य भूयागुंसस्य दिशो रुद्राविदस्थिरे रेषागुं सहस्रयोजने वदन्वानि जन्मसि नमो रुद्रेभ्यो ये पृथिव्यां येन तुते यन्विष्णो यश्च लोके चिदं भोजं भेदामि त्र्यम्बकं सुगन्धिं पुष्टिवर्धनम् उर्वारुकविबन्धनां मृत्योर्मुक्षीयमामृताय यो रुद्रो अग्नौ यो अप्सुर्यौषधीषु यो रुद्रो विश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु नमोऽस्तुषन्मायो विश्वस्य क्षयति भेषजस्य यक्ष्वामहेशौ मनसाय रुद्रं नमो विद्देव पशुरं पूर्वस्य अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभेषजोऽयं शिवाभिमनः एते सहस्रमयितं पासा मृत्यो मध्याय हन्तवे तानि यज्ञस्य मायया सर्वान् मृत्यवे स्वाहा मृत्यवे स्वाहा ॐ सदाशिव सयोषसेमावर्धन्तु वाङ्गिरः जिम्नेर्वाजे विरागतम् पादश्च मे प्रसवश्च मे प्रसिद्धिश्च मे प्रसिद्धिश्च मे धीतिश्च मे क्रतुश्च मे स्वरश्च मे श्लोकश्च मे श्रावश्च मे श्रुतिश्च मे ज्योतिश्च मे शुभश्च मे प्राणश्च मे अपानः मे व्यानश्च मे शुश्च मे चित्तं च महाधीतं च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रं च मे दक्षश्च मे बलं च महोयश्च मे सहश्च महायुश्च मे जरा च महात्मा च मे तनुश्च मे शर्म च मे वर्म च मे भुजा च मे वृद्धं च मे वृद्धिश्च मे सत्यं च मे श्रद्धा च मे जगच्च मे धनं च मे वसश्च मे यशश्च मे क्रीडा च मे मोरश्च मे जातं च मे जनिष्यमानं च मे सूक्तं च मे सुमृतं च मे वित्तं च मे वीर्यं च मे भवितं च मे भविष्यं च मे सुखं च मे शुभदं च मे अर्धं च मे अर्ध्यश्च मे क्लुप्तं च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे शञ्च मे मयश्च मे प्रियं च मे कामश्च मे कामश्च मे सौमनसश्च मे भद्रं च मे श्रेयश्च मे वत्सश्च मे यशश्च मे भगश्च मे प्रवीणं च मे चन्द्रा च मे धत्रा च मे क्षेमश्च मे धृतश्च मे विश्वं च मे महश्च मे महश्च मे संविश्च मे ज्ञात्रं च मे सूश्च मे वसूश्च मे शीलं च मे लयश्च मे मृतं च मे मृतं च मे लक्ष्मं च मे नामयश्च मे जीवादुश्च मे दीर्घायुत्वं च मे अनवरं च मे भयं च मे सुखं च मे शयनं च मे शोषा च मे सुदिनं च मे ऊर्ज मे सोदरा च मे वयश्च मे रसश्च मे कृतं च मे मधु च मे सग्धश्च मे समीधिश्च मे कृषश्च मे वृष्टिश्च मे चैत्रं च महोद्यज्यं च मे रजश्च मे राजश्च मे पुष्टं च मे पुष्टिश्च मे विभुच प्रभु च मे भौ च मे भोजश्च मे पूर्णं च मे हल्वाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गरश्च मे नवश्च मे श्यामाकाश्च मे नीवालाश्च मे अश्वाश्च मे मृत्तिकाश्च मे गिरयश्च मे तदन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वत्साश्च मे प्रियविश्च मे प्रियवी च मे दित्यवाच्च मे दित्यौरी च मे पञ्चाविश्च मे पञ्चावी च मे त्रिवत्सश्च मे त्रिवत्सा च मे तुल्यवाच्च मे त्रियौही च मे पष्टवा च मे पष्टौही च मे मुक्षा च मे वसा च मर्षभश्च मे परां चक्षुर्यज्ञेन कल्पता विश्रोत्रं यज्ञेन कल्पतां मनो यज्ञेन
वृक्षम् तीक्ष्णोद्यौ समवर्तत पद्भ्यां भोगर्दिशश्रोत्रात् तथा लोकागुं न कल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णमनवसस्वरतमसस्तिपारे सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा विवदन्ति धारा पुरस्ताद्यमुदाजहार सकलविद्वान् प्रतिदस्सरसः तमेवं विद्वान् अमृतस्य भवति नान्यः पन्था जनाय विद्यते यज्ञेन यज्ञवयजन्त देवाः तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानस्य दन्ते यत्र पूर्वे साध्याः सन्ति देवाः अद्यः सम्भूतपृथिवीरसाश्च विश्वकर्मणः समवर्तताधि तस्य पश्चात् विदधद्रूपमेति सत्पुरुषस्य
తెలిపకరా सूर्यस्य सर्वलिङ्गस्थापयति मन्त्रं पवित्रं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः भवे भवेनाति भवे भवस्वमां भवोद्भवाय नमः घोरघोरतरेभ्यः सर्वेभ्यः सर्वेभ्यो नमस्ते सर्वविद्यानामीश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदा शिवो हर समञ्चितमव्ययं परमप्रकाशमगोचरम् भेदवर्जितमप्रमेयमनन्तमाद्यमकल्मषम् निर्मलं निगमान्तमध्यममप्रतत्यमबोधकम् प्रातरेव हि मानसान्तर्भावये गुरुपादुकाम् प्रातरेव हि मानसान्तर्भावये गुरुपादुकाम् नादबिन्दुगणात्मरातरेव हि मानसान्तर्भावये गुरुपादुकाम् व्योमवद्बहिरन्तरस्थितमक्षरं निखिलात्मकम् केवलं परिशुद्धमेकमजन्महि प्रतिरूपकम् ब्रह्मतत्त्वविनिश्चयं निरतानुमोक्षसुबोधकम् प्रातरेव हि मानसान्तर्भावये गुरुपादुकाम् रूपमबुद्धितं त्रिदयैककूटनिवासिनम् निश्चलं निरतप्रकाशकनिर्मलं निजमूलकम् पश्चिमान्तरकेलनं निजशुद्धसंयमगोचरम् प्रातरेव हि मानसान्तर्भावये गुरुपादुकाम् प्रातरेव हि मानसान्तर्भावये गुरुपादुकाम् हृद्गतं विमलं मनोज्ञविभासितं परमाणुकम् नीलमध्यसुनीलसन्निभमादिबिन्दुनिजांशुतम् सूक्ष्मकर्णिकमध्यमस्थितविद्युदादिवि
తీసుకో